नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 31तमः श्लोकः अहमत्र पठामि। स्वधर्ममपि चावेक्ष्य न विगम्बितुमर्हसि धर्माद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते। अथ श्लोकस्य पदच्छेदः। स्वधर्मम् अपि च अवेक्ष्य न विगम्बितुम् अर्हसि धर्माद् हि युद्धाद् श्रेयः अन्यद् क्षत्रियस्य न विद्यते। अनन्तरं श्लोकस्य अन्वयः। स्वधर्मम् अवेक्ष्य अपि च विगम्बितुं न अर्हसि हि धर्माद् युद्धाद् श्रेयः क्षत्रियस्य अन्यद् न विद्यते। अथ श्लोकस्य सारांशः। भगवान् कृष्णः अर्जुनं प्रति इत्थम् अवदत्। क्षत्रियस्य धर्मम् अवगम्य धर्मयुद्धाद् व्यतिचलितुं त्वं न अर्हसि यतः धर्मयुद्धाद् श्रेयस्करः अन्यद् क्षत्रियस्य नास्ति। अतः त्वं युद्धं कुरु इत्येव भगवान् कृष्णः अर्जुनं प्रति उपदेशरूपेण प्रवदति। धन्यवादः।